अथ षट्षष्टितमः सर्गः। तम् तथा शोकसन्तप्तम् विलपन्तमनाथवत् मोहेन महता युक्तम् परिद्यूनमचेतसम्। ततः सौमित्रिराश्वस्य मुहूर्तादिव लक्ष्मणः रामम् सम्बोधयामास चरणौ चाभिपीडयन्। महता तपसा चापि महता चापि कर्मणा राज्ञा दशरथेनासील्लब्धो मृतमिवामरैः। तव चैव गुणैर्बद्धस्त्वद्वियोगान्महीपतिः राजा देवत्वमापन्नो भरतस्य यथा श्रुतम्। यदि दुःखमिदम् प्राप्तम् काकुत्स्थन सहिष्यसे प्राकृतश्चाल्पसत्त्वश्च इतरः कः सहिष्यति। आश्वासिहि नरः श्रेष्ठ प्राणिनः कस्य नापदः संस्पृशन्त्यग्निवद्राजन् क्षणेन व्यपयान्ति च। दुःखितो हि भवान् लोकांस्तेजसा यदि धक्ष्यते आर्ताः प्रजानरव्याघ्र क्वनु यास्यन्ति निर्वृतिम्। लोकस्वभाव एवैष ययातिर्नहुषात्मजः गतः शक्रेण सालोक्यमनयस्तम् समस्पृशत्। महर्षिर्यो वसिष्ठस्तु यः पितुर्नः पुरोहितः अह्नापुत्रशतम् जज्ञे तथैवास्य पुनर्हतम्। याचेयम् जगतो माता सर्वलोकनमस्कृता अस्याश्च चलनम् भूमेर्दृश्यते कोसलेश्वरा। यौ धर्मौ जगतो नेत्रौ यत्र सर्वम् प्रतिष्ठितम् आदित्यचन्द्रौ ग्रहणमभ्युपेतौ महाबलौ। सुमहान्त्यपि भूतानि देवाश्च पुरुषर्षभा न दैवस्य प्रमुञ्चन्ति सर्वभूतानि देहिनः। शक्रादिष्वपि देवेषु वर्तमानौ नयानयौ श्रूयेते नरशार्दूलनत्वम् शोचितुमर्हसि। मृतायामपि वैदेह्याम् नष्टायामपि राघव शोचितुम् नार्हसे वीर यथान्यः प्राकृतस्तथा। त्वद्विधा हि शोचन्ति सततम् सर्वदर्शनाः सुमहत्स्वपि कृच्छ्रेषु रामानिर्विण्णदर्शनाः। तत्त्वतो हि नरः श्रेष्ठ बुद्ध्या समनुचिन्तया बुद्ध्या युक्ता महाप्राज्ञा विजानन्ति शुभाशुभे। अदृष्टगुणदोषाणामध्रुवाणाम् तु कर्मणाम् नान्तरेण क्रियाम् तेषाम् फलमिष्टम् च वर्तते। मामेवम् हि पुरा वीरत्वमेव बहुशोक्तवान् अनुशिष्याद्धिको नु त्वामपि साक्षात् बृहस्पतिः। बुद्धिश्च ते महाप्राज्ञ देवैरपि दुरन्वया शोकेनाभिप्रसुप्तम् ते ज्ञानम् सम्बोधयाम्यहम्। दिव्यम् च मानुषम् चैवमात्मनश्च पराक्रमम् इक्ष्वाकुवृषभावेक्ष यतः स्वद्विषताम् वधे। किम् ते सर्वविनाशेन कृतेन पुरुषर्षभा तमेव तु रिपुम् पापम् विज्ञायोद्धर्तुमर्हसि। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे षट्षष्टितमः सर्गः।